एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः श्रीभगवान् उवाच श्रीभगवानुवाच श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः श्रद्धया परयोपेताः ते मे युक्ततमा मताः श्रद्धया परयोपेताः ते मे युक्ततमा मताः ये त्वक्षरम् one second, I'm losing my tune. ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते करेक्ट सर्वत्र चिन्त्यं च और चिन्त्यन् बोथ आर करेक्ट सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ये प्राप्नुवन्ति मामेव सर्वभूतहिते रताः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः Okay, from here onwards, new ones. क्लेशोऽधिकतरस्तेषाम् क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्तासक्तचेतसाम् क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् अव्यक्ता
हि गतिर्दुःखम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते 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 अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि ये तु सर्वाणि कर्माणि ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः मयि सन्न्यस्य मत्पराः मयि सन्न्यस्य मत्पराः ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन अनन्येनैव योगेन अनन्येनैव योगेन What is there? Ma or mam? Mam. Ma, right? Mam. Okay. Madhyayanta upasate. माध्यायन्त उपासते माध्यायन्त उपासते अनन्येनैव योगेन माध्यायन्त उपासते अनन्येनैव योगेन मां ध्यायन्त उपासते अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता ओके तेषामहं समुद्धर्ता तेषामहं समुद्धर्ता तेषामहं समुद्धर्ता मृत्युसंसारसागरात् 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 तेषामहं समुद्धर्ता मृत्युसंसारसागरात् तेषामहं समुद्धर्ता मृत्युसंसारसागरात् तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ भवामि न चिरात् पार्थ भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्यावेशितचेतसां मय्यावेशितचेतसाम् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् भवामि न चिरात् पार्थ मय्यावेशितचेतसां भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आधत्स्व okay? मय्येव मन आधत्स्व मय्येव मन आधत्स्व मय्येव मन आधत्स्व मयि बुद्धिं निवेशय sorry I lost my tune मयि बुद्धिं निवेशय मयि बुद्धिं निवेशय मयि बुद्धिं निवेशय
मय्येव मन आधत्स्व मयि बुद्धिं निवेशय मय्येव मन आधत्स्व मयि बुद्धिं निवेशय मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निविशिष्यसि मय्येव निवशिष्यसि मय्येव निव is निव it आम okay निवशिष्यसि मय्येव one second I'm just checking yeah in another book it is niva only okay nivasishyasi mayyeva ata urdhvanna samshayah निवसिष्यसि मय्येव अध ऊर्ध्वं न संशयः निवसिष्यसि मय्येव अथ ऊर्ध्वं न संशयः अथ चित्तं समाधातुम् अथ चित्तं समाधातुम् अथ चित्तं समाधातुम् न शक्नोषि मयि स्थिरम् न शक्नोषि मयि स्थिरम् न शक्नोषि मयि स्थिरम् अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः okay that okay अभ्यासयोगेन ततः अभ्यासयोगेन ततः अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय मामिच्छाप्तुं धनञ्जय मामिच्छाप्तुं धनञ्जय अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि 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 थोऽसि tha is big tha yeah अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मत्कर्म परमो भव मत्कर्म परमो भव अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि मदर्थमपि कर्माणि मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि कुर्वन् सिद्धिमवाप्स्यसि मवाप्स्यसि correct कुर्वन् सिद्धिमवाप्स्यसि कुर्वन् सिद्धिमवाप्स्यसि मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि two half letters are there no so it will be longer mavapsyasi because one half letter itself will be long
Two are there. So mavapsyasi. Okay, if I spend time of va, if I spend time for va, I can get the other two letters. Okay, avapsyasi. Okay. So no, Adhar, if let's say there is no is, only mavap is there. So va is long plus ip. So va, we don't say va, we say vap, right? okay, Vap. okay. Now there are two half letters. Vap and is also is there. So mavapsyasi. Okay. मधर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि Good. मधर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि Yes, see. See, no need to make it long. Okay, okay now. अथैतदप्यशत sorry शक्तोसि okay अथैतदप्यशक्तोसि अथैतदप्यशक्तोऽसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः कर्तुं मद्योगमाश्रितः कर्तुं मद्योगमाश्रितः अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् ततः कुरु यदात्मवान् ततः कुरु यदात्मवान् सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् सर्वकर्मफलत्यागं ततः कुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यासात् श्रेयो हि ज्ञानमभ्यासात् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाद् ध्यानं विशिष्यते ज्ञानाध्यानं विशिष्यते ज्ञानाध्यानं विशिष्यते श्रेयो हि ज्ञानमभ्यासात् सात् ज्ञानाध्यानं विशिष्यते श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः ध्यानात् कर्मफलत्यागः ध्यानात् कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम् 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 one second this mute okay ध्यानात् कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम् ध्यानात् कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम् ध्यानात् कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानाम् अद्वेष्टा सर्वभूतानाम् अद्वेष्टा सर्वभूतानाम्
मैत्रः करुण एव च. Sorry, ma'am. Ma'am, your pitch is low. I'm managing. Maitra Karuna Evach. Maitra Karuna मैत्रैः Evacha. करुण एव च. Okay. Maitra Karuna Evacha. अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च. अद्वेष्टा सर्वभूतानां मैत्र करुण एव च. अद्वेष्टा सर्वभूतानां मैत्र करुण एव च. निर्ममो निरहङ्कारः. निर्ममो निरहङ्कारः. निर्ममो निरहङ्कारः. समदुःखसुखः क्षमी. समदुःख सुखः सुखः. क्षमी. Okay. समदुःख सुखः क्षमी. निर्ममो निरहङ्कारः समदुःखसुखः क्षमी. निर्ममो निरहङ्कारः समदुःख सुखः क्षमी. निर्ममो निरहङ्कारः समदुःख सुखः क्षमी. सन्तुष्टः सततं योगी. सन्तुष्टः सततं योगी. सन्तुष्टः सततं योगी. यतात्मा दृढनिश्चयः. यथात्मा दृढनिश्चयः. यथात्मा दृढनिश्चयः. निश्चयं निश्चयं न उर्दि. निश्चयः. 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 सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः. सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः. सन्तुष्ट सततं योगी यतात्मा दृढनिश्चयः. मय्यर्पितमनो बुद्धिः. मय्यर्पितमनो बुद्धिः. मय्यर्पितमनो बुद्धिः. यो मद्भक्तः स मे प्रियः. यो मद्भक्तः स मे प्रियः. यो मद्भक्तः स मे प्रियः. मेप् प्रियः. मे प्रियः. मे प्रियः. मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः. मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः. मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः. यस्मान्नो द्विजते. ओके. यस्मान्नो द्विजते लोकः. यस्मान्नो द्विजते लोकः. यस्मान्नो द्विजते लोकः. लोकान्नो द्विजते च यः. लोकान्नो द्विजते. लोकान्नो द्विजते च यः. लोकान्नो द्विजते च यः. यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः. यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः.
यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः हर्षामर्षभयोद्वेगैर्हि हर्षामर्षभयोद्वेगैर्हि oh gair venda vegaihi we are splitting no gair will come if you are saying together okay okay vegair mukto we are okay breaking it so gaihi okay ma'am हर्षामर्षभयोद्वेगैहि हर्षामर्षभयोद्वेगैः हर्षाम okay okay मुक्तो यस्य च मे प्रियः मुक्तो यस्य च मे प्रियः मुक्तो यस्य च मे प्रियः हर्षामर्षभयोद्वेगैः मुक्तो यस्य च मे प्रियः हर्षामर्षभयोद्वेगैः मुक्तो यस्य च मे प्रियः हर्षामर्षभयोद्वेगैः मुक्तो यस्य च मे प्रियः अनपेक्षशुचिर्दक्षः अनपेक्षशुचिर्दक्षः अह वरुण अह is it there ma'am we can comment we can join अनपेक्षश इश शू இருக்குல்ல अनपेक्ष அது separately it is ksha right okay. anapek yes, we are holding pekshash shuchir dakshaha दक्षः ओके अनपेक्षशुचिर्दक्षः ksha plus sh ksha plus sh kshash anapekshash ha correct suchir suchir अनपेक्षशुचिर्दक्षः अनपेक्षशुचिर्दक्षः yeah it is little lot of cha no ksha irukku sha cha all are there same problem idaliyum vandadhu ma'am soundra lagariyum ide sha I will always struggle correct उदासीनो गतव्यथः उदासीनो गतव्यथः उदासीनो गतव्यथः अनपेक्षशुचिर्दक्षः उदासीनो गतव्यथः अनपेक्षशुचिर्दक्षः उदासीनो गतव्यथः अनपेक्षशुचिर्दक्षः उदासीनो गतव्यथः सर्वारम्भपरित्यागी सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि यो न हृष्यति न द्वेष्टि यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति न शोचति न
kakshati, na shochati, na kankshati. Yo na hrishyati na dveshti, na shochati na kankshati. Yo na hrishyati, na dveshti, na shochati, na kankshati. Yo na hrishyati, na dveshti, na shochati, na kankshati. Shubha shubha parityagi. Shubha Shubha Parityage. Shubha Shubha Parityage. Bhaktiman yasa me priyaha. Bhaktimanyassa me priyaha. Bhaktimanyassa me priyaha. Shubha shubha parityagi. Bhaktiman yasa me priyaha. Ma'am, one doubt, ma'am. When we pronounce Shubha, Shubha Parit, Pakum automatica or Ip count or ma'am, is it okay? When I pronounce, I felt Shubha, Shubha, Anga Ip Tapula, ma'am. I should not, Tappu automatically it is tappu. coming. Okay. It should not come. If it were to be pra, no, instead of pa, Then I then can you can use it. hold Okay. ip. Pa Okay. is only one sound, no, so no need to hold. That is all we all makes these Okay. mistakes. First we will not hold anything. After that Then we we'll go to start the holding other for stick. everything. We start holding everything. Okay. Then Okay. only after that the vandi ஒரு ஸ்திரமான ஒரு இதுக்கு வரும். But see, if you actually realize, there is no point in memorizing all these rules, because Automatically it should come. automatically it should like strike to us, because the how much ever we memorize, we should apply. No, we'll forget to apply. That's one thing. Another thing is, see, once now Bhagavad Gita, right, now we know the rules, we are able to apply, then only practice will help, right? So it's not like somebody keeps on repeating. That is not a good way to learn also. Like not a smart way. Like na அதே சொல்லனதே சொல்லிண்டே Correct. இருந்தா of course you will get it, but you won't know how to apply this elsewhere. Yeah, அதை ma'am. மட்டும் When தான் you சொல்ல say முடியும். last class, when you said I was revising the last class, you said Padma hold, ensure you hold for the two words, two letters together. Ensure half letters, please hold, so that alla padanjirthu, ma'am. So I am very careful. Okay, I have to Good. be careful. I have to be First, careful. that's Appa, what we'll still make mistakes while chanting. No, we'll know we should not make. We'll still make, but at least we'll be mindful about. Okay, we did this. We know that we made a there mistake. is a vast difference, ma'am. If I hold and I chant the mantra, vast difference. I can. One more thing you should do when you have time. No, anyway, you're attending Veda class. See, this it's raining. I'll just close the window. It's making a lot of noise. 1 second. This Anuswar rule is there, no? That you apply and chant. See, while teaching, not everybody is at the same level. So if I start saying in im எல்லாத்துக்கும் im போடுறது தான் easy, beginners கெல்லாம். So நான் வந்து look at what is following அப்படியெல்லாம் explain பண்ணா they'll run away. So that's why in Veda class also they said it should come out. You will feel it and automatically you will. If I teach you the rules, you will get confused. As and when you just note it down, as and when you will automatically know the rule. That's what you she will was automatically correct. இங்கு இன்னு அது இங்கு இன்னு இம்மு இது மூணும் தான் மாறி மாறி வரும். You will understand it automatically. I will not. இங்கு இங்கு இன்னு அந்த இது வரணும், இந்த இஞ்சு அந்த மாதிரி. So that if you apply and chant, no, it is like vibrations are completely different. I can't even describe. That's the ultimate level. So that's why Vedic chants are so nice to hear, no? Like these men and all chant with Rudram, everything. So nice. The moment you hear, no, you start feeling very positive about everything. That's the power of these chants, actually. So now, I'm just putting him everywhere. Actually, you are actually rightly saying we are only misusing. We are not only not carrying it. You are in first sloka you said in correctly, so I also practiced it.
I think idle first or second sloka. Teshan, okay, or somewhere you said the correct. Then I also practiced. Correct. So it will come. If you can't like theory is good, but sometimes suddenly it will occur to us. Okay, this is what it is. Good. Shubha Shubha Parityagi Bhaktimanya Same Priyaha. Shubha Shubha Parityagi Bhaktimanya Same Priyaha. Shubha Shubha Parityagi Bhaktimanya Same Priyaha. Samas Shatrau Cha Mitre Cha. Samashatrau cha mitre cha. Samashatrau cha mitre cha. Tatha manapamanayoho. Tatha manapamanayoho. Tatha manapamanayoho. Samas Shatrau Cha Mitre Cha. Tatha manapamanayoho. Samashatrau cha mitre cha. Tatha manapamanayoho. Samashatrau cha mitre cha tatha manapamanayoho. Shitoshna Sukha Dukkheshu. Shitokshna sukha dukkheshu. Shitokshna sukha dukkheshu. Samasvanga Vivarjitaha. Samasanga vivarjitaha. Samasanga vivarjitaha. Yeah, correct. Shitoshna Sukha Dukkheshu. Samasanga Vivarjitaha. शीतोक्ष्ण सुख दुःखेषु समसंग विवर्जितः शीतोक्ष्ण सुख दुःखेषु समसंग विवर्जितः Tulyanindastutirmauni. तुल्यनिन्दास्तुतिर्मौनी तुल्यनिन्दास्तुतिर्मौनी Santushto yena kenachit. सन्तुष्टो येन केनचित् सन्तुष्टो येन केनचित् Tulyanindastutirmauni. Santushto yena kenachit. तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् Aniketaस्थि. One second. Sthita, no? Sthita ramatihi. Okay. Aniketa ramatihi. Aniketa Stiramati Matihi Stiramati Sthita or sthira? Sthira, is it? Stiram. Okay. I'll change it. Actually, the sloka meaning is whether you get praised or you get insulted. Both stiram, you have to be in same stiramati. Your mind should be in Sthiram. Ah. Okay. Both you should, take it like react the same way. Aniketa sthira. Okay, sthira. Okay. Sthira matihi. Aniketa Stiramatihi. Aniketa Stiramatihi. Bhaktiman me, hold the ip, okay? Bhaktiman me priyo naraha. भक्तिमान में प्रियो नरः भक्तिमान में प्रियो नरः अनिकेतस्थिरमतिः भक्तिमान मे प्रियो नरः अनिकेतस्थिरमतिः
भक्तिमान् मे प्रियो नरः अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदम् ये तु धर्म्यामृतमिदम् ये तु धर्म्यामृतमिदम् धर्म्याम वेंडा धर्म्या that's it धर्म्या ओके मैम ओके ओके ये तु ये तु धर्म्या धर्म्यामृतमिदम् ओके ओके करेक्ट मृतमिदं सेपरेट ये तु धर्म्यामृत ऑटोमेटिक ये तु mr धर्म्यामृतमिदं when मृत this kind of c kind of thing comes no we'll never hold unless there is a visargam vanda hold பண்ணுவோம் இல்லனா it is mr mrityu मृतमिदं dr na यथोक्तं पर्युपासते यथोक्तं पर्युपासते यथोक्तं पर्युपासते ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमाः श्रद्धधाना मत्परमाः श्रद्धधाना मत्परमाः भक्तास्तेतीव मे प्रिया lost my tune भक्तास्तेस्तीव मे प्रियाः भक्तास्तेतीव मे प्रियाः भक्तास्तेतीव मे प्रियाः श्रद्धाना मत्परमाः भक्तास्तेतीव मे प्रियाः श्रद्धधाना मत्परमाः भक्तास्तेतीव मे प्रियाः श्रद्धधाना मत्परमाः भक्तास्तेतीव मे प्रियाः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12 इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12 I'll just stop.